वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य जुलै प्रथम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। प्रवाचिका सद्गुणा चिंतकिंदी, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। करोनायाः बीए चत्वारि बीए पञ्च रूपांतर कीटाणवः अधुना प्रपंचस्य दशाधिक एकशत देशेषु पुनः व्याप्ताः भवन्ति। एतस्मात् करोना समूलतया न गता इत्येवं ज्ञायते। अतः प्रजाः इतोपि जागरूकतया व्यवहरेयुः इत्येवं प्रपञ्चारोग्यसंस्था ह्यः सूचितवती। भारतस्य इस्रो अन्तरिक्षपरिशोधना संस्था ह्यः PSLV-C त्रिपञ्चाशत् नाम अग्नियानस्य प्रयोगं कृत्वा सफला अभवत्। अस्मिन् प्रयोगे इस्रो संस्था DSEO, न्यूसर्, स्कूब एकम् इत्यादीन् त्रीन् कृत्रिमोपग्रहान् निर्णीतकक्षायां प्रावेशितवती। भारतस्य HPCL संस्था प्रोजेक्ट दिल विथाउट बिल नाम विनूतन कार्यक्रमं ह्यः प्रारब्धवती। अस्य कार्यक्रमस्य आधारेण HPCL संस्था दीन प्रजाभ्यः निःशुल्क रूपेण हृदयशस्त्रचिकित्सां कारयिष्यति इति। महाराष्ट्र राज्यस्य मुख्यमंत्री उद्धव ठाकरे महोदयः परह्यः रात्रौ पदवीत्यागं कृतवान् आसीत्। तस्मात् विविध राजनैतिक नायकानां सहकारेण एकनाथ शिंदे महोदयः ह्यः नूतन मुख्यमंत्री रूपेण देवेंद्र फडणवीस महोदयः उपमुख्यमंत्री रूपेण च प्रमाणस्वीकारं कृतवन्तौ आस्ताम्। आंध्रप्रदेशस्य मार्गपरिवाहनशाखा अद्य आरभ्य सर्वलोकयानेषु चीटिका विक्रयणं डिजिटल माध्यमेन अपि कर्तुं ह्यः निर्णयं स्वीकृतवती। तस्मात् जनाः अद्य आरभ्य चीटिका स्वीकरणसमये डेबिट कार्ड, क्रेडिट कार्ड, फोन पे, गूगल पे, पेटीएम इत्यादिभिः माध्यमैः धनं प्रदातुं शक्यते इति। तेलंगाणायाः राज्यपाला श्रीमती तमिलसै महोदया ह्यः राष्ट्रीय वैद्य दिवसोत्सवस्य अवसरे सर्वेभ्यः वैद्येभ्यः शुभाशयान् प्रकटयित्वा करोना काले वैद्याः स्वप्राणान् अपरिगणय्य रुग्णेभ्यः विशेषरूपेण सेवां कृतवन्तः इत्येवम् उक्तवती आसीत् इति वार्ताः। अद्यतनं सुभाषितम्। अग्निरापस्त्रियो मूर्खाः सर्पाराजकुलानि च नित्यं यत्नेन सेव्यानि सद्यः प्राणहरानि षट्। भावः, अग्निः, जलं, महिलाः, मूर्खाः, सर्पाः, राजकुलानि इत्यादिभिः षड्भिः सह जागरूकतया व्यवहरणीयं, नो चेत् अस्माकं प्राणाः सद्यः एव गच्छन्ति इति।